प्रागे निशमनया स्वीय षट्सूरुवीक्षया काञ्चमादुरुत्या सुदलभुवि फले प्राप्यते न चिदस्त्वभू तादृशभाद् हिरण्यान्विद कशिभु भवान् सौरिचान् कंसभग्नानि ये नान् प्रदर्श्य स्वभदमनयथा पूर्वपुत्रान् मरीषे हे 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 द्विजेन्द्रं बहुलाश्वं नृभदिं च भक्तिपूर्णौ युगभक्त्वमनुग्रहीतु कामो विथिलां प्राभिथ तापसै समेत कच्चल्पमूतृभयोर्युगमल्लिखेतो के ये केन भूरि अन्येन दत्तिनृदै सबलौ धनाद्यै तुल्यं प्रसेदिद तथा दश मुक्तिमाप्याय त्विजदनयमृधिं तत्प्रलाभानवित्वौ। द्विजदनयमृधिं निरुद्यातिति किल हदयन् विश्ववोढाप्यसोढिष्णोर्घर्वौ विनेतु त्वयिमनुजधिया कुण्ठितां सास्यबुद्धि तत्त्वारूढां विधातुं परमथमपदप्रेक्षणे नेतिमये भष्टांगष्टास्य बुद्धा पुनरपि तवधु उभेक्षया कष्टवाद पष्टो जादो अदतदवसरे वारगामा मैत्या धत्रोषिधोऽसौ नवमसुधौ रुधौ विप्रवर्यप्ररोधौ श्रुत्वा शक्रे प्रतिज्ञाम् आनुभगृदसुध सन्निवेश्ये कृशानो माही स द्विजनिलयखदो णजालैर्मखात्रये वृन्दानसूदिकेकं पुनरभिसहसा दृष्टनष्टे कुमारे यां यामैन्द्रीं तधान्या सुरवरणघरी विद्यया साध्यसमोघोत्योगभदिष्यम्

शक्रधां न निरुन्ध्रां शुक्लिष्टदृष्टिं स्थिधमदविजयं पश्य पश्येथिवा पारे त्वं प्राधदर्श किमभितमसां दूरदूरं पदौ ते त्रासीनं भुजंगादिवसयनदले दिव्यपूषायुधाये आदेदम पीदशेनम प्रदिनवजलद श्यामलं श्रीमधंगम मूर्तीनामि सिधारो परमिगदिश्रूणां येहवर्द्धं श्रुधीना मेव त्वं परात्मन् प्रियसगसहितो नेमिदक्षेमरूपो युवां मामेव त्वा अधिकविवृधान् दर् हिदधया विभिन्नौ सन्द्रष्टुं स्वयमघमघार्षम् द्विजसुधान् नयेथं त्राखेथान् इति खलु विधीर्णान् पुनरमो त् धायाद प्रणुतमहिमा पाण्डुजनुषय एवं नानाविहारै जगदभिरमयल् धृष्णिवंशं प्रभुष्णल् ईजानो यज्ञभेदे अदुलविधृधुवि प्रीणयन्ने नेद्रा भूभारक्षेपदो भात् पदकमलजुषां मोक्षणाय ब्रह्मैव साक्षात् यदुषु मनुजदारूषिदस्त्वं जलासी प्रायेण त्वारवध्या अवृध दै ददा नारदस्त्वत्र सात्र तस्माले कदाचित् खलु सुक्रुधनिधि सत्वत्पिधातो भक्ता नाम प्रयायि शश खलु मधिमान् प्रातो विज्ञानसारं सहिलजनहिदय अधुनास्ते पदर्याय शोयो कृष्णावधारो जयति तव विभो यत्र सौहार्द भीति स्नेहद्वेषानुराग प्रभृति विरधुले आश्रम योग भेद आदि धीर्वा समस्त अमृतपदमघु सर्पद सवलोका सत्वम विश्वार्थी सांधे पवन पुरपते भक्ति पूरथे शपूहया